ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। अथ श्रीदत्तात्रेयस्तोत्रम्। जटाधरम् पाण्डुरङ्गम् शूलहस्तम् कृपानिधिम् सर्वरोगहरम् देवम् दत्तात्रेयम् अहम् भजे। अस्य श्रीदत्तात्रेयस्तोत्रमहामन्त्रस्य भगवान् नारदर्षिः, अनुष्टुप् छन्दः, श्रीदत्तः परमात्मा देवता, श्रीदत्तात्रेयप्रसादसिद्ध्यर्थे प्रीत्यर्थे जपे विनियोगः। नारद उवाच। जगत्पुत्पत्तिकर्त्रे च स्थितिसंहारहेतवे भवपाशविमुक्ताय दत्तात्रेय नमोऽस्तु ते, दत्तात्रेय नमोऽस्तु ते। जरा।